ಸಂಕರಾಲಂಕಾರಗಳು ಸಂಕರಾಲಂಕಾರೇ ಯದಾ ಅಲಂಕಾರೋ ಅಲಂಕಾರಾಂತರಛಾಯಾಂ ಗೃಹ್ಣಾತಿ ತದಾ ವ್ಯಂಗ್ಯಸ್ಯ ಪ್ರಾಧಾನ್ಯೇನ ಅವಿವಕ್ಷಿತತ್ವಾತ್ ನ ಧ್ವನಿವಿಷಯತ್ವಂ ನೀರಕ್ಷೀರನ್ಯಾಯೇನ ದ್ವಯೋರಲಂಕಾರಯೋಃ ಸಂಯೋಗಃ ಸಂಕರಃ इति उच्यते। अलङ्कारः धर्मशास्त्रेऽपि निरक्षीरन्यायेन एव संयोगः संकरः। अन्यान्यशास्त्रे संकरः अस्ति वा न ज्ञायते। अलङ्कारशास्त्रे संकरः अस्ति, धर्मशास्त्रे च संकरः, वर्णसंकरः। निरक्षीरन्यायेन एव द्वयोः वर्णयोः संयोगः भवति चेत् वर्णसंकरः भवति। तत्र पृथक् कर्तुं न शक्यते, पृथक् विवेकः तत्र नास्ति। ब्राह्मणपुरुषेण क्षत्रियस्त्रियाम् उत्पन्नः कः इति प्रश्नः। संकरः, संकरवर्णः। एवं कथञ्चित् मिक्सिङ्ग् भवतु, तत् अयं कः इति वक्तुं न शक्यते। तथा बहुत्र इदानीं तथा चलति। संकरालङ्कारे किं भवति, एकः अलङ्कारः अन्य अलङ्कारच्छायाम् अनुगृह्णाति, अन्य अलङ्कारस्य सौन्दर्यं किञ्चित् पुष्णाति, छाया सौन्दर्यं किञ्चित् पुष्णाति, किन्तु अयमेव प्रधानः इति तु नास्ति। तत्र श्लोके स्पष्टं भवति। श्लोकार्थः अस्माभिः पूर्वस्मिन् वर्गे दृष्टः आसीत् वस्तुतः। शशिवदनावसित सरसिज नयना सितकुन्द दशनपङ्क्तिरियं गगन जलस्थल संभव हृदयाकारा कृता विष्णु। एष एव इदानीम् अत्र प्रदर्शयति। विग्रहः इत्थं भवति। अत्र शशि वदनम् अस्याः इति एकः विग्रहः। शशि वदनम् अस्याः, अस्याः सुन्दर्याः चन्द्रः एव मुखम्, चन्द्रः एव मुखम्, यस्याः एवमेव चन्द्रः वदनं यस्याः सा चन्द्रवदना। तर्हि रूपकालङ्कारः भवति। मुखं चन्द्रः इत्यादि रूपकालङ्कारः अत्र अस्ति इति भवति। किन्तु तद्वद्वा वदनम् अस्याः इति, तद्वत् शशिवत् वदनम् अस्याः, शशिवदना इत्युपमितसमासः। मुखम् एव चन्द्रः यस्याः इति स्वीक्रियते चेत् कर्मधारयसमासः भवति। विद्या एव धनं, विद्याधनम् इति वर्तते। किन्तु एवं स्वीक्रियते चेत् उपमितसमासः भवति। सामान्यस्य अप्रयोगः स्यात्, सामान्य अप्रयोगे उपमितसमासः। तर्हि शशिवदना एकस्मिन् शब्दे निश्चयः नास्ति। असित सरसिज नयना वक्तुं शक्यते वा? अयमेव अलङ्कारः कवेः विवक्षितः अस्ति। रूपकं स्वीकरोति वा? उपमां स्वीकरोति वा? किं स्वीकरोति?
वक्तुं न शक्यते। लोचनकारैरपि न उक्तं। भवतः भयमेव मास्तु। लोचनकारः लोचनकारः सामर्थ्यं निराकर्तुं न शक्यम्। सामर्थ्यं कस्मिन् मनुष्ये किं भवति न ज्ञायते। वक्तुम् अत्र ब्रह्मज्ञानेन मया कोऽपि अत्र स्वीकर्तुं न शक्यः। सहृदयः स्वेच्छया यं कञ्चन अलङ्कारं स्वीकरोति चेत् सः अन्य अलङ्कारच्छायाम् अनुगृह्णाति। अन्यस्यापि अलङ्कारस्य तत्र किमुच्यते सौन्दर्यं किञ्चित् उत्पादयति। तदा एष एव प्रधानः इति तु न भवति। तदेव सः कथयति अत्र व्यङ्ग्यस्य एव प्रधानता अस्ति इति न विवक्षति। व्यङ्ग्यस्य प्राधान्येन अविवक्षितत्वात् इदानीं किं भवति, प्राचीनसिद्धान्तः भवति। दुर्गालङ्घितविग्रहो मनसिजं सम्मीलयं तेजसा इत्यादि श्लोके भानुदेव नृपतिपरकः अर्थः वाच्यः इति स्थितं प्रकृतत्वात्। शिवपरकः अन्यः अर्थः अस्ति, सः व्यङ्ग्यः इति प्राचीनाः वदन्ति। शिवपरकः अर्थः वाच्यः इति वक्तुं न शक्यते। संयोगादयः आगत्य तत्र प्राकरणिके अर्थे अभिधां नियन्त्रयन्ति। अभिधायाः नियन्त्रणे जाते सति सा एकं वाच्यार्थं प्रकृतं प्रतिपाद्य विरता भवति। विरता पुनः अन्यमर्थं प्रतिपादयितुं न प्रवर्तते। तस्मात् भानुदेव नृपतिपरकः अर्थः वाच्या अस्ति। प्रकरणफलात् वाच्यमर्थं प्रतिपादितवती अभिधावृत्तिः शिवपरकमर्थं न प्रतिपादयति। द्वितीये अर्थे अस्य अप्रवृत्तिः एव। किन्तु व्युत्पन्नानां मनसि तु शिवपरकार्थापि स्फुरति। तर्हि स्फुरति चेत् गतिः चिन्तनीया। कथमेवं स्फुरति, कया वृत्त्या इति प्रश्नः। अभिधा इत्युक्तवन्तः एकवारं प्रकृतम् अर्थं प्रतिपाद्य विरता सा पुनः न प्रवर्तते, अन्यमर्थं प्रतिपादयति। लक्षणास्तु इति चेत् लक्षणायाः बीजं न पश्यामः। पारिशेष्यात् व्यञ्जना इति प्राचीना वदन्ति। व्यञ्जनया शिवपरकः अर्थः। कदाचित् अयमेव श्लोकः शिववर्णने स्वीक्रियते चेत् भानुदेव नृपतिपरकार्थः व्यङ्ग्यः। अत्र किं भवति, तथैव कान्सेप्ट् अत्रैव अस्ति। शशिवदना इत्यस्ति। शशि एव वदनम् अस्याः इति कृत्वा रूपकालङ्कारः स्वीक्रियते चेत् उपमालङ्कारः अपि स्फुरति खलु मनसि। शशि इव वदनम् अस्याः उपमालङ्कारः। तर्हि रूपकं प्रथमं वयं स्वीकुर्मः चेत् उपमालङ्कारः परं मनसि स्फुरन् सः व्यङ्ग्यः इति वक्तव्यं। किन्तु व्यङ्ग्यस्य एव प्रधानता इति तु श्लोके न दृश्यते। अत्र संकरः निरक्षिरन्यायेन संकरः। पृथक् कर्तुं न शक्यं। यान् शब्दान् यानि अक्षराणि अवलम्ब्य रूपकमस्ति तानि अक्षराणि अवलम्ब्य उपमा अस्ति। भिन्नभिन्नवाक्ये चेत् संसृष्टिः इत्युच्यते। चिरतण्डुलन्यायेन संयोगः संसृष्टिः भवति। संसृष्टौ
मिश्रितानां पदार्थानां पृथक्करणं शक्यम्। संसृष्टिः नाम संसर्गः। संसृष्टि इति क्सिन् प्रत्ययः, संसर्गः इति घञ् प्रत्ययः। किन्तु अत्र पृथक् कर्तुं न शक्यते। यत्किञ्चित् एकः अलङ्कारः वाच्यरूपेण स्वीक्रियते चेत् अन्यः अलङ्कारः व्यङ्ग्यः इति अङ्गीक्रियते। कश्चित् कालिदासप्रियः शशी इव वदनम् अस्याः इति सम्यक् भाति इति अभिप्रैति। तर्हि रूपकं व्यङ्ग्यम् अस्ति। रूपकं व्यङ्ग्यमेव भवति। कदाचित् अनन्तभट्टप्रियादयः सन्ति चेत् रूपकमेव दृढं भवति, रूपकमेव वाच्यमस्ति। तर्हि उपमा व्यङ्ग्या भवति। चम्पूभारतकर्ता अनन्तभट्टस्य चम्पूभारतमस्ति अस्माकं ग्रन्थालये। रूपकं रचयति। रूपकं लुप्तोपमा एव। वाचकलोपः अस्ति खलु, वाचकलोपः अस्ति, धर्मलोपः अस्ति। लुप्तोपमालङ्कारः अलङ्कारः एव खलु। तस्मात् कः अलङ्कारः? द्वयोः अलङ्कारयोः निरक्षीरन्यायेन मिश्रणम्। एकं स्वीक्रियते चेत् अपरम् आगच्छति। तथैव निरक्षीरयोः मिश्रणं यदा भवति तत्र कश्चित् क्षीरं पिबति चेत् नीरमपि पीतं भवति। यत्किञ्चित् एकम् इच्छति द्वयमपि भवति। नीरक्षीरयोः सम्मिश्रणं कुत्र दृश्यते? अत्र क्षीरविक्रयणं करोति कश्चित्। भवान् कदाचित् पश्यति खलु। सः नीरेण क्षीरं मिश्रयति। तदा कश्चित् तद्दृष्ट्वा जलं स्यादेतत् इति पिबेत्। तदा जलेन साकं क्षीरमपि गच्छति। एवं यदि एकं गृह्णाति चेत् अन्यदपि आगच्छति। निरक्षीरन्यायेन संयोगः संकरः। अत्र अयमेव अर्थः प्रधानः इति तु कवेः विवक्षितः न दृश्यते। अर्थः तदपि निरक्षीरमिश्रणमेव भवति। निरक्षीरन्यायः नरसिंहन्यायः इत्यपि उच्यते। एव परमहंसः इति शब्दस्य अर्थः अस्माकं सम्प्रदाये तथा हंसः परमहंसः इति यदा उच्यते, हंसः नाम उन्नतः एव सन्न्यासी भवति, परमहंसः ततोपि उन्नतः। यथा देहात्मभावः इदानीं निरक्षीरन्यायेन मिश्रितः दृश्यते खलु। देहस्य आत्मनः तथा सम्मिश्रणमस्ति पश्यामृते मिथुनीकृत्य। तदिदानीं पृथक् ग्रहणीयम्। जगदन्यत् अहमन्यः, देह अन्यः अहमन्यः। तदायं परमः हंसः भवति। एवं सम्प्रदाये अस्माकं परमहंसादिशब्दानां इत्थमेव व्याख्यानम्। तत्र तस्मात् संकरालङ्कारे ध्वनिरन्तर्भवति इति वक्तुं न शक्यं। तत्र कः प्रधानः कः अप्रधानः इति निश्चयो न। अस्माकं ध्वनौ तु व्यङ्ग्य एव प्रधानः इति दृश्यते।
अलङ्कारद्वय संभावनायां तु वाच्यं व्यङ्ग्ययोः समं प्राधान्यम्। यत्र अलङ्कारद्वयम् ईदृशस्थले सम्भवति अलङ्कारद्वय संभावना, एवम् अन्यान्य अलङ्काराणामपि मिश्रणं भवति। रूपकम् उत्प्रेक्षा भवति, कदाचित् उपमा उत्प्रेक्षा भवति, एवं नाना सम्मिश्रणं भवति। बहूनाम् अलङ्काराणामपि मिश्रणं भवति, बहूनाम्। तथा द्वयोः अलङ्कारयोः संभावना अस्ति चेत् तत्र वाच्यव्यङ्ग्ययोः समं प्राधान्यं मन्तव्यम्। अयमेव अर्थः प्रधानः, वाच्य एव प्रधानः, व्यङ्ग्ये एव प्रधानः इति तु नास्ति। अत एव तस्य शङ्करः इति नाम। अयं ध्वनिकाव्यम् इति न व्यपदिश्यते। अथ वाच्योपसर्जनीभावेन व्यङ्ग्यस्य तत्र अवस्थानं तदा सोऽपि ध्वनिविषयोस्तु न तु स एव ध्वनिरिति वक्तुं शक्यम्। यदि अलङ्कारद्वयसंभावना अस्ति शङ्कराद्यलङ्कारेषु, तत्र कयाचित् युक्त्या भवद्भिः वाच्योपसर्जनीभावेन व्यङ्ग्यस्य एव तत्र अवस्थानमस्ति, वाच्यः अप्रधानः व्यङ्ग्ये एव प्रधानतया व्यवतिष्ठते इत्यस्ति वा, तर्हि सोऽपि ध्वनिः न। तादृशप्रसङ्गः भवद्भिः प्रदर्श्यते चेत् ध्वनिकाव्यरूपेण स्वीकारः अस्माभिः क्रियते। सोऽपि ध्वनिविषयः तो सम्यक् अस्ति, किन्तु न तु स एव ध्वनिः। केवलं शङ्करालङ्कार एव न ध्वनिः। ध्वनेः लक्षणमेव युक्तमुक्तम् अस्माभिः। यत्र वाक्यादिशैलीव्यङ्ग्ये ध्वनिकाव्यदर्शनमिति एकमस्ति। ध्वनेः लक्षणमुक्तवान् खलु इदानीं। यत्रार्थशब्दो वा समर्थम् उपसर्जनीकृतत्वार्थौ व्यङ्ग्यः काव्यविशेषः तद्ध्वनिरिति ध्वनिरित्यत्र उपसर्जनीकृतत्वार्थौ शङ्करालङ्कारे तद् न समन्वयति। तस्मात् शङ्करालङ्काराः ध्वनिः न भवति, अथवा अस्माकं ध्वनिकाव्यं शङ्करालङ्कारप्रकारेषु न अन्तर्भवति। कदाचित् शङ्करस्थले भवद्भिः युक्त्या व्यङ्ग्यः प्रधानतया अस्ति इति प्रदर्श्यते वा, तर्हि तस्य काव्यस्य ध्वनौ अन्तर्भावः भवति। शङ्करत्वं न सिद्ध्यति, ध्वनौ स्वीकारः भवति। पर्यायोक्तनिर्दिष्टन्यायः। पर्यायोक्तालङ्कारे इत्थमेव उक्तम्। पर्यायोक्तालङ्कारे यदि वाच्यः एव अप्रधानः व्यङ्ग्यार्थे एव विवक्षितः इति उच्यते, स एव चमत्कारकारी इति फलं कुत्रचित् लभ्यते, तर्हि तस्य ध्वनौ अन्तर्भावः भवति। अन्यथा पर्यायोक्त अलङ्कारः नमस्तस्मै कृतौ येन मुदा राहुवधूकुचौ। राहुवध्वाः स्तनौ येन व्यर्थीकृतौ तं वन्दे, तस्मै नमः। अत्र वाच्यार्थः यदि तथा सम्यक् नास्ति, पर्यायकथनेन उक्तः विष्णुः एव सम्यक् अस्ति, स एव वक्तुम् इष्टः अपि अर्थः तर्हि व्यङ्ग्ये अन्तर्भावः तु न, ध्वनौ अन्तर्भावः तु तथा नास्ति। एवं वाक्यभङ्गी पर्यायकथनम् एवं न उक्तवान्, एवम् उक्तवान्, तर्हि एवं पर्यायकथनशैली एव सम्यक् अस्ति इत्यनु भूयते। अत्रैव प्रधानता दृश्यते। तर्हि
पर्यायोक्त अलंकार वाक्यस्य एव प्राधान्यम्। अलंकारः इत्यनेन ज्ञायते अयं वाक्यार्थः। अलंकार्यः एव प्रधानः। पर्यायोक्त निर्दिष्ट न्यायात् इति एकं वाक्यं वर्तते। अथ च वाच्योपतर्जनीभावेन व्यङ्ग्यस्य तत्र अवस्थानं तदा सोऽपि ध्वनि विषयः अस्तु न तु स एव ध्वनिः वक्तुं शक्यं पर्यायोक्तनिर्दिष्टन्यायात् इति एकमेव वाक्यं हिन्दीजनानां भिन्नं वाक्यं। हम करते हैं इसलिए कुशलं वा इति पृच्छन्तु हिन्दीजना कहते सब ठीक है। भवान् श्वः हिन्दीभाषया वक्तुमिच्छति, ठीक है क्या, सम्यक् अस्मि इति उत्तरं वदति न जाने। काशी मध्ये पश्यतु कदाचित् काश्यां तिरुपतौ अपि बहवः ते शिक्षं लभ्यते। हिंदी जनानामस्ति हिंदी भाषा सर्वैः ज्ञायते एवमस्ति। ये भी चलता है क्या? सर्वैः वस्तुतः न ज्ञायते इति तेषां विवेकः न। इदानीं तादृश व्यङ्ग्यघटित अलङ्कारेषु अन्यतमः अस्ति अप्रस्तुतप्रशंसा, ब्यूटिफुल् अलङ्कारः। अप्रस्तुतप्रशंसायामपि यदा सामान्यविशेषभावनिमित्तनिमित्तिभावाद्वा अभिधीयमानस्य अप्रस्तुतस्य प्रतीयमानेन प्रस्तुतेन अभिसम्बन्धः तदा अभिधीयमान प्रतीयमानयोः सममेव प्राधान्यम्। अपि च शङ्करालङ्कारे अपि च क्वचित् शङ्करोक्तेः एव ध्वनिसम्भावनां निराकरोति। किमुक्तवान्? अपि च शङ्करालङ्कारे क्वचित् शङ्करोक्तेः एव ध्वनिसम्भावनां निराकरोति। उक्तिरेव शङ्करोक्तिरेव ध्वनिसम्भावनां निराकरोति। एवं शङ्करालङ्कारे अपि शङ्करोक्तिरेव कथयति यत् इदं ध्वनिकाव्यं न भवति। शङ्कर उक्तिः या अस्ति कविना कृता शङ्करात्मक उक्तिः, सा उक्तिः एव ज्ञापयति यत् अहं ध्वनिकाव्येन अस्मि, शङ्करप्रकारे। शङ्करः अस्ति चेत् अयं ब्राह्मणो वा क्षत्रियो वा शूद्रो वा वैश्यो वा वक्तुं न शक्यम्। शङ्करेण एव ज्ञाप्यते यत् अयं कथञ्चित् वर्णेन अन्तर्भवति। साङ्कर्यं नाम तथा शङ्करालङ्कारस्थलेऽपि क्वचित् शङ्करोक्तिः एव कथयति यत् शङ्करोक्तिः एव ध्वनिसम्भावनां निराकरोति। ध्वनेः संभावनाम् अपलपति। ध्वनि संभावना का निराकरण कर देता है। अप्रस्तुत प्रशंसायामपि यदा सामान्य विशेषभाव निमित्त निमित्ति भावाद्वा
अभिधीयमानस्य अप्रस्तुतस्य प्रतीयमानेन प्रस्तुतेन अभिसम्बन्धः तदा अभिधीयमान प्रतीयमानयोः सममेव प्राधान्यम्। अप्रस्तुत प्रशंसालङ्कारः इति अलङ्कारशास्त्रे बहु प्रसिद्धः अलङ्कारः। अन्योक्तिः इति कश्चन काव्यप्रकारः अस्ति। अन्योक्तिगतिताः काव्यप्रकाराः अप्रस्तुतप्रशंसायाम् अन्तर्भवन्ति। अप्रस्तुतप्रशंसा प्रशंसा नाम कथनम् इत्यर्थः। शंस व्यक्तायां वाचि प्रशंसा। अप्रस्तुतस्य एव अत्र अभिधानं कथनं भवति। तत्र अप्रस्तुतस्य कथनम् एव रमणीयं भवति। अप्रस्तुतः अर्थः एव अत्र अलङ्करोति। तस्मात् अप्रस्तुत अलङ्कारः अप्रस्तुतप्रशंसालङ्कारः अप्रस्तुत कथनालङ्कारः इत्यादिकं न व्यवहृतवन्तः। अप्रस्तुतप्रशंसा इति। प्रशंसा नाम किञ्चित् श्रेष्ठबुद्ध्या उन्नतदृष्ट्या कथयति इत्यर्थः। अप्रस्तुतप्रशंसा अप्रस्तुतप्रशंसास्य कायत्र प्रस्तुताश्रया एकस्कृति शकुन्तलेषु योन्यं शक्रा न याचते इति चन्द्रालोके। अप्रस्तुतप्रशंसा स्यात् कायत्र प्रस्तुताश्रया। प्रस्तुताश्रया अप्रस्तुतप्रशंसा भवति। प्रस्तुताश्रया अप्रस्तुतप्रशंसा अलङ्कारः भवति। प्रस्तुतः अर्थः यः भवति सः तत्र व्यङ्ग्यः भवति। प्रस्तुतः अर्थः व्यङ्ग्यः, अप्रस्तुतः अर्थः वाच्यः भवति। अप्रस्तुतम् अर्थं कविः वर्णयति। तेन प्रस्तुतं विवक्षितं प्रकृतम् अर्थं गमयति। अप्रस्तुतप्रशंसालङ्कारः तत्र व्यङ्ग्यार्थापेक्षया यत् अप्रस्तुतस्य प्रस्तावः कविना क्रियते स एव सुन्दरः इति कृत्वा अप्रस्तुतप्रशंसालङ्कारः इति ग्रहणं कृतमस्ति। अप्रस्तुतस्य कथनमेव रमणीयं भवति। सत्यं तथा अग्निर्माणवकः इत्यादि सिंहो माणवक इत्यादिषु मानवः सिंहवदस्ति सदृश्यं विद्यते, तथापि सिंहो माणवकः इति माणवकसिंहयोः अभेदः एव चमत्कारकारी भवति। अत्रापि तथा उदाहरणवाक्यं तेन इत्थं प्रदत्तमस्ति। एकस्कृति शकुन्तेषु योन्यं शक्रा न याचते। शकुन्तेषु पक्षिषु एकः कृति, एकः एव बुद्धिमान् इत्यपि अर्थः, विवेकी इत्यपि अर्थः। कृति नाम विद्वान् इत्यर्थः अस्ति अमरकोशे। कृति पुण्यशाली इत्यपि अर्थः। कृतम् अस्य अस्ति इति कृति पुण्यवान्। बहुत्र कृति नाम पुण्यवान् इत्यपि प्रयोगः। एकः कृति शकुन्ते, शकुन्ता नाम पक्षी, पक्षिषु एकः बुद्धिमान् अथवा भाग्यशाली अस्ति यः शक्रात् अन्यं न याचते, इन्द्रात् अन्यं न याचते। सः याचते चेत् इन्द्रं याचते, अन्यं न याचते। चातकपक्षी, चातकपक्षी तृषानिवारणार्थम् इन्द्रं प्रार्थयति। वृष्टिं करोतु, वर्षतु वर्षतु इति कथयति। सः सामान्यं जनम् आगत्य जलं ददातु इति न प्रार्थयति। सः शक्रात् अन्यं न याचते। एवं कश्चित् भिक्षुकः अस्ति, सः ये अत्यन्तं दानसमर्थाः सन्ति ते केवलं विप्राः सन्ति, दानसमर्थाः दानमनस्काः। तादृशाः केवलं प्रायः पुरप्रदेशे विप्राः स्युः, केवलं तानेव प्रार्थयन्ति।
एवं मार्गगमनकाले ददातु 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 एवं न प्रार्थयति, तस्य वेल्यू न भवति तदा। किन्तु सः तादृशं जनमेव याचते। भिक्षुकस्य वस्तुतः श्लाघा प्रस्तुतः भिक्षुकस्य श्लाघायां कर्तव्यायां कविः उक्तवान् एककृति शकुन्तलेषु योन्यं शक्रान् न। कः अर्थः रमणीयः इति भिक्षुकपरकः अर्थः व्यङ्ग्यः, सः रमणीयो वा अथवा चातकपक्षीपरकः अर्थः पश्यतु अलङ्कारः अप्रस्तुतप्रशंसा अलङ्कारः चातकपक्षी वाक्यार्थः वाक्यप्राधान्ये सति अलङ्कारत्वं व्यङ्ग्यप्राधान्ये सति ध्वनित्वम्। अलङ्कार्यः अर्थः सुन्दरः भवति इति वक्तुं न शक्यते, अलङ्कारस्तु सुन्दरः भवेत्। केचन जनाः मेकअप इत्यादिकं बहु कुर्वन्ति, अलङ्कारसामग्र्यमपि कण्ठे स्थापयन्ति, सम्यक् एवं कुर्वन्ति, किन्तु ते मूलतः सुन्दराः इति वक्तुं न शक्यते। तैः धारिताः अंशाः सुन्दराः भवन्ति। अत एव कुरूपा बहुचेष्टिता इति कथयति। कुरूपा महिला बहु एक्शन करोति, कुरूपा बहु चेष्टिता, तत् सम्यक् जातं वा, तत् सम्यक् अस्ति वा, तत् सम्यक् अस्ति वा, बहु लेपनं करोति, बहु भवति। अतः अलङ्कारसामग्री सर्वत्र रमणीया भवति, किन्तु अलङ्कार्यः जनः अलङ्कृतः जनः सुन्दरः इति वक्तुं न शक्यते। अलङ्कारादिषु सा एव स्थितिः। उत्प्रेक्षालङ्कारे धूमस्तोमं तमश्चङ्के कोटी विरह सुष्मणाम्। धूमः अन्धकारः, एतयोर्मध्ये सादृश्यम् अत्र व्यङ्ग्यमस्ति। तत् व्यङ्ग्यार्थानुसन्धानेन यः चमत्कारः भवति ततः अपि अधिकचमत्कारः, अत्यधिकचमत्कारः वाच्यार्थानुसन्धाने भवति। धूमस्तोमं तमश्चङ्के कोटी विरहदुष्मणां कोकपक्षिणीनां विरहाग्निजन्यः धूमः अयमन्धकारः इति अहं सम्भावयामि। वाच्यार्थः रमणीयः, व्यङ्ग्यार्थः अकिञ्चित्करः। वाच्यार्थः व्यङ्ग्यं पोषयति, किन्तु पोष्यमाणः अपि व्यङ्ग्यार्थः तथा न सुन्दरः। एवं कश्चित् सम्यक् पेण्ट् धृत्वा शर्ट् धृत्वा, शर्ट् बहु सम्यक् अस्ति भोः, भवान् सम्यक् नास्ति इति वक्तुं न शक्यते। शर्ट् सम्यक् अस्ति, अलङ्कारः। भोजनं सम्यक् आसीत् वा, सम्यक् आसीत्, आचार्यस्तावत् तावत् कृतमासीत्, तत् बहु सम्यक् आसीत्, आचार बहु। भोजनं सम्यक् नास्ति इति वक्तुं न शक्यं, न वक्तव्यं च पुनः। शिष्टाचारः तथा नास्ति, एवं किमपि उच्यते। अथवा भोजनस्य आदौ सूप् प्रदत्तमस्ति, एवं किमपि, तत् बहु सम्यक् अस्ति। अन्यत् न उत्थापयति, अन्यवार्ता एव नास्ति। एवमेव अविधीयमानस्य अप्रस्तुतस्य तत्रापि इदानीम् अप्रस्तुतम् अर्थं कविः वर्णयति, तेन प्रस्तुतः अर्थः वेद्यते चेत् प्रस्तुताप्रस्तुतयोः कश्चित् सम्बन्धः आवश्यकः। अन्यथा यस्य अर्थः स्फूर्तः स्यात् खलु। एककृति शकुन्तलेषु योन्यं शक्रान् न याचते इत्यनेन भिक्षुकः सम्यक् विवेकी भिक्षुकः एव प्रतीयते, तर्हि वाच्यस्य व्यङ्ग्यस्य च मध्ये कश्चित् सम्बन्धः आवश्यकः, सः सम्बन्धः त्रिधा भवति।
सामान्य विशेष भाव संबंध, कार्यकारण भाव संबंध, सादृश्य संबंध त्रिधा भवति वस्तुतः अत्र द्विधा एव प्रदर्शितमस्ति। इदानीं मया यदुक्तमस्ति तत् सादृश्यसम्बन्धे प्राचीनसिद्धान्तानुसारेण वदन्ति। इदानीं मया उक्तं यदस्ति तत् परिष्कृतं सामान्य विशेषभावेन सम्बन्धः भवति। तत्र उदयानन्दे अस्ति नरोरौय उदासते प्रक्षिप्योदर्शिषं कक्षे शेरते देभिमारुतम् विहाय वैरं सामर्षे नरोरौय उदासते प्रक्षिप्योदर्शिषं कक्षे शेरते देभिमारुतम् इति माघकाव्यस्य इदं पद्यं। तत् बलरामः कथयति। सामर्षे अर्थात अमर्षः नाम असहनं कोपः। विहाय वैरं सामर्षे नरोरौ य उदास सामर्षे कुपिते शत्रौ यः नरः वैरं कृत्वा कुपिते मनुष्ये शत्रौ यः उदासते औदासीन्येन तिष्ठति सः प्रक्षिप्योदर्शिषं कक्षे शेरते देभिमारुतम्। उदर्शिषं प्रक्षिप्योदर्शिषं कक्षे शेरते देभिमारुतम् अर्थात ज्वलन्तम् अग्निं कक्षे स्थापयित्वा अग्निः जलं नास्ति एवं पुस्तकवत् एवं प्रक्षिप्योदर्शिषं कक्षे अभिमारुतं ते शेरते मारुताभिमुख्येन शयनं कुर्वन्ति। इति वाच्यार्थः। कुपिते शत्रौ यः औदासीन्येन तिष्ठति ये तिष्ठन्ति ते स्वकक्षे ज्वलन्तम् अग्निं स्थापयन्तः मारुताभिमुख्येन शयनं कुर्वन्ति। इति बलरामः कृष्णं चोदयति। शिशुपालं हन्तुं कृष्ण तथा उत्सुकः नासीत् पूर्वं तदा एवं कथयति। अत्र सामान्येन विशेषः प्रतीयते। वस्तुतः भवान् शत्रोः पुरस्तात् सहिष्णुतां प्रदर्शयति चेत् नश्यति। प्रकृतः तद्वक्तव्यमस्ति बलरामस्य। किन्तु सः कथयति वैरं कृत्वा शत्रौ यः शत्रुषु सहिष्णुतां प्रदर्शयति सः नश्यति। पश्यतु वैरिषु सहिष्णुता प्रदर्शकाः इति सामान्यरूपी अर्थः। तादृशेषु अन्यतमः कृष्णः विशेषः। तस्मात् सामान्यरूपेण वाच्यार्थेन विशेषः कृष्णः प्रतीयते। शिशुपालादयः प्रतिदिनं कृष्णं शत्रुरूपेण स्वीकृत्य नाना दुष्कार्याणि कुर्वन्तः तदापि तूष्णीम् अस्ति। तादृशः कृष्णः प्रतीयते। तर्हि सामान्य विशेषभावसम्बन्धः अत्र शत्रुषु वैरं कृत्वा शत्रवः कुपिताः यदा भवन्ति तदा तूष्णीम् अवस्था तूष्णीं तिष्ठन्ति इति सामान्यरूपः। तादृशे अन्यतमः कृष्णः सः प्रतीयते।
तर्हि सामान्यभूतेन वाच्यार्थेन विशेषरूपी कृष्णरूपार्थः प्रतीयते। सामान्यः अप्रस्तुतः अर्थः, विशेषः प्रस्तुतः सः प्रतीयते। तादृशसम्बन्धेनापि भवति, कार्यकारणभावसम्बन्धेनापि भवति। हृतसारमेन्दुमण्डलं दमयन्ती वदनाय वेचसा कृतमध्यबिलं विलोक्यते हृतगम्भीरखनी खनीलिमा इति नैषधीयचरितस्य तदपि अस्ति। एवं बहु अस्ति। तदेव अत्र दीक्षितानामपि आनन्दवर्धनः अप्रस्तुतप्रशंसायामपि सामान्य विशेषभावात् निमित्तनिमित्ति भावात् वा अर्थात् कार्यकारणभावात् वा अभिधीयमानः अप्रस्तुतः अर्थः, प्रतीयमानः अर्थः प्रस्तुतः, अभिधीयमानः वाच्यरूपेण प्रतिपाद्यमानः अप्रस्तुतः। यः प्रस्तुतत्वेन वक्तव्यः सः प्रतीयमानः। तयोर्मध्ये यः सम्बन्धः अभिसम्बन्धः तदा अभिधीयमानप्रतीयमानयोः सममेव प्राधान्यम्। तो हि अयमेव प्रधानः इति अत्र वक्तुं न शक्यते। प्रधानाप्रधानभावः सामान्य विशेषयोर्मध्ये द्वयोः समं प्राधान्यम्। नैयायिका पुनः तथा उच्यते चेत् एवं कुर्युः, विशिष्टं शुद्धात् नातिरिच्यते। किन्तु शुद्धेन व्यवहारः न भवति, विशिष्टेन एव व्यवहारः। तस्मात् समं प्राधान्यम्। विशेषः शुद्धम् अतिक्रम्य न तिष्ठति। शुद्धः अपि विशेषं विना न तिष्ठति। अविनाभावसम्बन्धः सर्वदा तिष्ठति। अयमेव प्रधानः इति तत्र नैव भवति। समप्राधान्ये आगते सति ध्वनित्वं भङ्क्तम्। अप्रस्तुतप्रशंसालङ्कारे सर्वं ध्वनिकाव्यम् अन्तर्भवतु इति वक्तुं न शक्यते। समप्राधान्यात् अस्माकं ध्वनिकाव्येषु व्यङ्ग्यः प्रधानः। समप्राधान्यमागतं चेत् कथं? पश्यन्तु, भवन्तः जानन्ति योगशास्त्रे ईश्वरलक्षणे एकं सूत्रमस्ति। ईश्वरप्रणिधानाद्वा इति सूत्रात् परं पाकैः अपरामृष्टः पुरुषविशेषः ईश्वरः। तत्र ईश्वरः कीदृशः इत्युच्यते? ईश्वरात् उत्कृष्टः अन्यः जीवः नास्ति, ईश्वरतुल्यः अपि अन्यः नास्ति। तुल्यत्वे सति स्वसङ्कल्पभङ्गः। ईश्वरतुल्यः अन्यः मुक्तपुरुषः अस्ति चेत् किं भवति? इदं ब्रह्माण्डमिदानीं नश्यतु इति ईश्वरः एकः सङ्कल्पः, अन्यः नास्तु इति गते। तदा ब्रह्माण्डं नश्यति वा न नश्यति वा? विरोधः भवति। तस्मात् अतिशय साम्यातिशयरहितः इति उक्तं खलु। तत्र साम्यातिशयरहितः स्वसाम्यमपि अन्येन सार्धं नास्ति, अतिशयः अपि अन्येन नास्ति, अन्यस्य नास्ति। ईश्वरात् उत्कृष्टः अपि अन्यः नास्ति, ईश्वरतुल्यः अपि अन्यः नास्ति। ये तस्मिन्
ईश्वरात् निकृष्टाः ध्वनिकायोऽपि ध्वनितुल्यत्वमागतं वा तर्हि उत्तमत्वं भग्नम् अन्यतमम् अनन्यत्वं भग्नम् गुणीभूतव्यङ्ग्यप्रकारेषु अष्टसु एकः प्रकारः अस्ति समप्राधान्यम् उमामुखे बिम्बफलादरोष्ठे व्यावकारयामास विलोचनानि इत्यत्र कः अर्थः प्रधानः इति वक्तुमेव न शक्यते समप्रधानता अस्ति तदा ध्वनिकाव्यं न भवति सममेव प्राधान्यम् एवं कारणम् अस्ति अतः अत्र अप्रस्तुतप्रशंसालङ्कारः यद्यपि अत्यन्तं सुन्दरः अलङ्कारः अस्ति अयं किन्तु ध्वनिकाव्यं तु न वाच्यचमत्कारः वाच्यार्थरमणीयतां दृष्ट्वा कश्चित् मुह्यति चेत् पदम् कश्चित् महान् भक्तः मुमुक्षु महान् भक्ताः नाम मुमुक्षु एव भवति सामान्यतः भक्ताः इति ये उच्यन्ते ते ओरिजिनली न भक्ताः भक्तः न प्रार्थयति मद्भक्तः एतद् विज्ञाय मद्भावायोपपद्यते इत्यादि यः श्रेष्ठः भक्तः उच्यते सः न सः वस्तुतः भक्तः प्रार्थकः न भक्तः ज्ञानी च भरतर्ष ज्ञानी तो आत्मैव मे मतः विविधाः भक्ताः सन्ति किन्तु तादृशभक्त्या किमपि महत् न तादृशः कश्चित् महान् मुमुक्षु भक्तः नारायणं साक्षात् दृष्टः नारायणं साक्षात् दृष्ट्वा अहो तव मुखम् अहो तव नेत्रम् इति वर्णयति चेत् नारायणः साधु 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 इति कथयति एकनिमेषाभ्यन्तरे अन्तर्हितो भवति बाह्यसौन्दर्यं मुमुक्षुः पश्यति ओ तव कंपनी किम् अस्ति नारायणः प्रत्यक्षः भवति भवान् किं प्रार्थयति नारायण एव प्रत्यक्षो भवति भवान् किं प्रार्थयति कश्चित् चक्रं चक्रस्य दुर्लभम् इति चिन्तयनागतः चक्रपानं कर्तव्यं इति आगच्छन् आसीत् इदानीं चक्रं मया पेयम् इति चिन्तयनागच्छन् मार्गे कामधेनुः लब्धः समर्थ रामदास स्वामी कामधेनुः आगता मार्गे कामधेनुः वत्सा भक्ता किमावश्यकम् इति पृष्टवती पूर्वपुण्यं पश्यति सा अस्य किमावश्यकं भवतः चक्रं ददातु शीघ्रं चक्रं ददातु कामधेनुः चक्रं ददातु इत्युक्तः चक्रं दत्तं कामधेनुः अन्तर्हितः स्वर्गात् कामधेनुः आगता अस्ति चक्रं प्रार्थयति समर्थ रामदास स्वामिभिः उक्तं मया न उक्तम् अत एव मया पृष्टं नारायणः लभ्यते चेत् किं प्रार्थयति नारायणस्य सौन्दर्यादिकं वर्णयति चेत् सः न मुमुक्षुः प्रत्यक्षनारायणं दृष्ट्वा तथा कथयति
एवमेव अप्रस्तुतप्रश्नं वाच्यचमत्कारमेव दृष्ट्वा कश्चित् मुच्यते चेत् रसपर्यन्तं न गच्छति। तो वाच्यचमत्कारस्य चिन्तनं तद् बुद्धिमात्रे तिष्ठति, तथापि अन्तः प्रवेशनीयमस्ति रसपर्यन्तम्। एतत् सर्वं सूक्ष्ममस्ति, तत् काव्यं सम्यक् अवलोक्यते चेत् अनुभूयते। भिन्नस्तराः सहृदयत्वं बहु शुद्धमावश्यकं, तदा एतत् सर्वम् अनुभूयते। बाह्यचमत्कारः पारमार्थिकः नास्ति। यद्यपि अप्रस्तुतप्रशंसालङ्कारश्लोकः सुन्दरः दृश्यते, तथापि नास्ति। समाप्यते खलु, प्रायः समाप्यते, मूलं समाप्यते। इतोपि विरामात् पूर्वं वर्गद्वयं लभ्यते, अवश्यं द्वचनम् एकत्र किञ्चित् बहु नास्ति, किञ्चित् What do you